ओम वाजश मे प्रसवश मे प्रयदिश मे प्रसिदिश मे धीदिश मे क्रश मे स्वरश मे श्लोकश मे सर्वश मे सुरुच मे ज्योतिष मे स्वच मे यज्ञेन कल्पन्ताम प्राणच मे पानच मे व्यानच मे शुच मे चित्तंच मे आदितंच मे वाच मे मनच मे चक्षुष मे श्रोत्रंच मे दशच मे बलंच मे जनेन कल्पन्ताम ओजस मे सच मे आत्मा च मे तनु च मे धर्म च मे वर्म च मे गानि च मे सेनि च मे परोगुगि च मे शरीराणि च मे आयुष्य मे जरा च मे जनेन कल्पन्ताम जैठं च मे आधिपत्यं च मे मन्युष मे भाम च मे मच मे भच मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बरखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्ध च मे सत्यं सजनेन कल्पन्ताम सत्यं च मे सदा च मे जगत मे धनं च मे विश्वं च मे मा च मे क्रीडा च मे मोद च मे जातं च मे जनिक्षमाणं च मे सूक्तं च मे सुखितं च मे जनेन कल्पन्तां ऋतं च मे मृतं च मे यजमं च मे नाम यच मे जीवात् च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जनेन कल्पन्तां जन्ता च मे धता च मे क्षेम च मे दिश च मे विश्वं च मे मा च मे संविच मे न्यात्रं च मे सूच मे प्रसूच मे धीरं च मे दयश्च मे जनेन कल्पन्तां संच मे मयश्च मे प्रियं च मे नुकाम च मे काम च मे सौमनस च मे भग च मे द्रविडं च मे भद्रं च मे श्रेय च मे बसी यच मे जस च मे जनेन कल्पन्तां ऊर्च मे सोनिता च मे पयश मे रस च मे घृतं च मे मधु च मे सखि च मे सपेत च मे कृखि च मे वृद्धि च मे जैत्रं च मे और विद्यं च मे जनेन कल्पन्तां रैश्च मे रायश्च मे पुष्टं च मे पुटि च मे विभुच मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चित्तं च मे नं च मे च मे जनेन कल्पन्तां वित्तं च मे वेद्यं च मे भूतं च मे भविग च मे सुगं च मे सुपथ्यं च मर्धं च मरिधि च मे क्लृप्तं च मे क्लृ च मे मति च मे सुमति च मे जनेन कल्पन्तां व्रीहय च मे जवा च मे माखा च मे तिला च मे मुद्गा च मे कल्वा च मे प्रियंगवच मे नवच मे श्यामा का च मे नीवारा च मे गोधूमा च मे मसूरा च मे जनेन कल्पन्तां अस्मा च मे मृदिका च मे गिरय च मे पर्वता च मे सिकता च मे वनस्पतय च मे हिरण्यं च मे यच मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जनेन कल्पन्तां अग्नि च मे आप च मे वीरुध च मे ओखदय च मे किठपचा च मे किठपचा च मे ग्राम्या च मे पशव आरण्या च मे वित्तं च मे विधि च मे भूतं च मे भूत च मे जनेन कल्पन्तां बसु च मे बससि च मे कर्म च मे सखि च मे सचम एम चम इत्या च मे गति च मे जनेन कल्पन्तां अग्नि च मे एन्द च मे सोम च मे एन्द च मे सविता च मे एन्द च मे सरस्वती च मे एन्द च मे पूका च मे एन्द च मे बृहस्पति च मे एन्द च मे जनेन कल्पन्तां मृष च मे एन्द च मे वरुण च मे एन्द च मे धाता च मे एन्द च मे तुषा च मे एन्द च मे मरुत च मे एन्द च मे विश्वे च मे देवा एन्द च मे जनेन कल्पन्तां पृथ्वी च मे एन्द च मे तरिक्षं च मे एन्द च मे द्यौ च मे एन्द च मे समा च मे एन्द च मे नक्षत्राणि च मे एन्द च मे दिश च मे एन्द च मे जनेन कल्पन्तां अग्गुसु च मे रश्मि च मे दाव्य च मे धिपति च मे उपागु च मे तर्जाम च मे ऐन्द्रवायव च मे मैत्रा वरुण च मे आश्विन च मे प्रतिपसान च मे शुक्र च मे मंथी च मे जनेन कल्पन्तां आग्रहण च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च मे ऐन्द्राग्न च मे महावैश्वदेव च मे मरुततीया च मे निकेवल्य च मे सावित्र च मे सारस्वत च मे पार्निवत च मे हार्योजन च मे जनेन कल्पन्तां सृच च मे चमसा च मे वायुव्यानि च मे द्रौड़कलश च मे ग्रावाण च मे धिकवणे च मे पूतभ च मे आदवनीय च मे वेदि च मे बरे च मे बभृत च मे सुगाकार च मे जनेन कल्पन्तां अग्नि च मे घर्म च मे कच मे सूर्य च मे प्राण च मे समेद च मे पृथ्वी च मे दिति च मे द्यौ च मे गुलयः सकरयोधिष च मे जनेन कल्पन्तां व्रतं च मे तव च मे तप च मे संवत्सर च मे होरात्रे उर्वशी बिभ्रतन्तरे च मे जनेन कल्पन्तां एका च मे त्रिश च मे त्रिश च मे पंच च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पंचविंशति च मे पंचविंशति च मे
सप्तविगुं सरिचमे सप्तविगुं सरिचमे नवविगुं सरिचमे नवविगुं सरिचम एकत्रिगुं सचम एकत्रिगुं सचमे जनेन कल्पन्ताम चतस्रशमे टौचमे द्वादशमे द्वादशमे खोडशमे विगुं सरिचमे चतुर्विगुं सरिचमे चतुर्विगुं सरिचमे इष्टाविगुं सरिचमे द्वात्रिगुं सचमे खतृगुं सचमे चत्वारिगुं सचमे चतुर्चत्वारिगुं सचमे इष्टाचत्वारिगुं सचमे जनेन कल्पन्ताम वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा कर्तवे स्वाहा बसवे स्वाहा हर्पदये स्वाहा नेमुग्धाय स्वाहा मुग्धाय वैनघोषिनाय स्वाहा विनघोषिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनसपतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्ते रान्मित्राय जनता सिजमन ऊर्जे त्वा विषयित्वा पजानान् त्वाधिपत्याय आयुजनेन कृतां प्राणो जनेन कृतां चक्षुजनेन कृतां कुसोत्रञ्जनेन कृतां वाग्जनेन कल्पतां मनोजनेन कल्पतां आत्माजनेन कल्पतां ब्रह्माजनेन कल्पतां ज्योतिजनेन कल्पतां कुशजनेन कल्पतां पृषञ्जनेन कल्पतां जन्योजनेन कल्पतां सोमश्चजुचरिकसामचप्रयचरथन्तरञ्च सदेवा अगन्मामृता अमुपप्रजापतेः प्रजा अभूमवेट् स्वाहा उम्मर्चं वाचं प्रपदे मनोजजो प्रपदे साम प्राणं प्रपदे चचो श्रोत्रं प्रपदे वागो जः सहोजो मयि प्राणापानो जन्मे छिदं चचको हृदयसमनसो वातित्रेणं बृहस्पतिमे ददातु सन्नो भवतु भुवनस्य जगते भूर्भुवः स्वः।